ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಅಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಶನಿವಾರ ಸ್ನೇಹಿತರೆ ಇವತ್ತಿನ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಪಾರಣ ಮಾಡ್ತಿರುವಂಥ ಒಂದು ವಿಶೇಷವಾದಂಥ ಸ್ತೋತ್ರ ಅದು ಪಂಚಮುಖಿ ಮಾರುತಿಯ ಒಂದು ಸ್ತೋತ್ರ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಗೊತ್ತಿರೋ ಹಾಗೆ ಪಂಚಮುಖಿ ಮಾರುತಿ ವಿಶೇಷವಾದಂಥ ಶಕ್ತಿಯನ್ನು ಪಡ್ಕೊಂಡಿರುವಂಥ ಒಂದು ಮಾರುತಿಯ ಸ್ತೋತ್ರವನ್ನು ಈ ದಿನ ನಿಮಗೆ ಪಾರಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ ಭಕ್ತಿಯಿಂದ ಕೇಳಿಸ್ಕೊಳ್ಳಿ ನಿಮ್ಮ ಕಷ್ಟಕಾರ್ಪಣೆ ಎಲ್ಲವನ್ನ ದೂರ ಮಾಡು ಅಂತ ಹೇಳಿ ಪಂಚಮುಖಿ ಆಂಜನೇಯರನ್ನ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡ್ತಾ ಶ್ಲೋಕಪಾರಣವನ್ನು ಶುರು ಮಾಡೋಣ ಬನ್ನಿ ಕಪಿ ಪೂರ್ವಂ ಪೂರ್ವ ದಕ್ಷಿಣೆ ನಾರಸಿಂಹಂ ಗರುಡಮುಖಮಪೀ ಪಶ್ಚಾದು ಸೂಕರ್ಯಂ ಹಯವದನಮತೋರ್ಧ್ವಂ ಚಿಂತೆಯೇತು ವಾಯುಸೂನು सकलदुरितहरन्दं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरन्दम् रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि पिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि पिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरन्दं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरदं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरन्दं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरन्तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि पिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरदं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि पिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहर तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि पिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरन्दं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं सकलदुरितहरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुढमुखमपि पश्चादुत्तरे सुकरास्यं हयवदनमतोर्ध्वं चिन्तयेत् वायुसूनुं तं रामदूतं नमामि